ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागं च स्तनूभिः विषेमदेवहितं यदायुः स्वस्ति न इन्द्रो रुद्रस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न स्कार्प्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दत्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वस्मि सत्यं वस्मि अवत्ममाम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुशानुमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवस्वद्वतात्तात् अवोदरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वम् आत्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वोऽष्टिष्ठति सर्वं जगदिदं दयलयमेष्यति सर्वं जगदिदं दयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाग्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारास्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम्। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्यमिन्द्रस्य अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारकपरतरः अर्धेन्दुरचितं तारेण रुद्धिम् एतत्तव मनुष्यरूपं गकारकपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वाराच्यान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सगुंविता सन्धिः सैषा गणेशविद्या गणकऋषिके निःश्रुद्रायित्री चन्द्रका। ॐ श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं तदञ्च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुभूषितं भक्तानुकम्पिनं देवं जगत्कारुणमच्युतम् आविर्भूतचुष्टादौ विकुते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदर्वशीर्षं योदिते सा ब्रह्मभूयाय कल्पते सा सर्वविघ्नैर्नन्नबाधिते सा सर्वतः सुखमेधसे सा पञ्चमहापापात् प्रमुच्यते सायमदीयानो दिवसकृतं पापं नाशयति प्रातरदीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो भवति
सर्वत्रादियानो विघ्नो भवति धर्मार्थकाममोक्षं स विन्दति इदमदर्वशिष्यमवशिष्यानदेयं यो यदि मोहादासतमापियान् भवति सहस्रावर्तनाद्यम्यं काममदीते तं तमनेन साधयेत् अनेन गणपतिमभिषन्तति सवाग्मी भवति चतुर्दाज्यामनस्यन्नं जपति सा विद्यावान् भवति इत्यतर्वणवाक्यम् ब्रह्मध्याचरणं विद्या न बिभेति कदा जनेति ये दूर्वाङ्कुरैरजति सा वैष्णवनो भवति यो लाभैरेजति सा यशोवान् सा भेदवान् भवति यो मोदकसहस्रेण यशसवाप्युतफलमवाप्नोति यस्साज्य समिद्भिर्यजति सा सर्वं लभते अष्टौ ब्राह्मणान् संव्यग्रावित्रा सूर्यवर्ष्वस्वी भवति सूर्यग्रहे महानद्या प्रतिभा सन्निधौ वा जप्त्वा छत्रमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महा अव्यवायात् प्रमुच्यते सा सर्वविद्भवति एवं वेद इत्युपनिषत्। ओम शांति शांति शांतिः। ओम भद्रं कर्णेभ्यः शृणुयाम देवाः भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागं च स्तनूभिः विषेम देवहितं यदायुः। स्वस्ति न इन्द्रो रुद्रस्रवाः स्वस्ति न भूषा विश्ववेदाः स्वस्ति न सात्यो अरिष्टदेविः स्वस्ति नो बृहस्पतिर्ददातु। ओम शांति शांति शांतिः।